नमस्कार मित्राणि, शुभसन्ध्या। तो सम्प्रति वयं संस्कृतशिक्षणपद्धतीनां सम्पर्के मुख्यतः इतोपि 30 प्रश्नान् अत्र आलोचनां कुर्मः एव। तर्हि पूर्वमपि वयं भिन्नभिन्नसत्रेषु प्रायः एकादश सेट् अभ्यासं कृतवन्तः। सर्वं भवन्तः ऐ बटन् तः प्राप्तुं शक्नुवन्ति। तर्हि आरम्भं कुर्मः सम्प्रति। ततः पूर्वम् अहं वक्तुम् इच्छामि, यदि भवन्तः नियुक्तिसम्पर्के सूचना प्राप्तुम् इच्छन्ति तर्हि भवन्तः अनुक्षणमेव संस्कृत मीडियम् इन्स्टाग्राम् मध्ये माम् अनुकरणं कर्तुम् अर्हन्ति। पुनश्च तत्सम्बन्धीय PDF आदिकं यदि भवन्तः इच्छन्ति, अड्वर्टैस्मेण्ट् इत्यादिकं, तद् भवन्तः टेलिग्राम् तः प्राप्स्यन्ति एव। तर्हि अचिरात् एव प्रारम्भं कुर्मः। हाँ, प्रथमः प्रश्नः अस्ति, पश्यन्तु। पुस्तकविधि अनुवादस्य क्रमानुसारं वर्तते। पुस्तकविधि इतं विषयं त्यजतु एव। अनुवादस्य क्रमानुसारं वर्तते। अनुवादस्य क्रम इत्युक्ते कः क्रमः भवति सम्यक् रूपेण पुस्तकविधि अनुसारम् अनुवादस्य कः क्रमः भवति। सरलात् कठिनं वाक्यं प्रति, सरलात् मिश्रितवाक्यं प्रति, कठिनात् सरलं वाक्यं प्रति, कठिनात् मिश्रितवाक्यानि प्रति। यदि पश्यामः चेत् तत्र सम्यक् विकल्पः किं भवति, अस्माकं भाषामनोविज्ञानम् अपि वदति, शिक्षणसिद्धान्तः अपि वदन्ति यत् सर्वदा अस्माकं लक्ष्यं किं भवेत्, सरलात् कठिनं प्रति। अर्थात् प्रथम उत्तरमेव अत्र सम्यक् भवति, सरलात् कठिनं प्रति एव अस्माकं गमनं भवति एव। पुस्तकविधि मध्ये किम् उल्लिखितं भवति, अनुवादस्य क्रमः कः भवति, सरलात् कठिनं प्रति एव गमनं भवति। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। केवलम् एवम् इति न, अत्र इति न, यत्र कुत्रापि अस्ति सर्वत्र अस्माकं किं नियमः भवति, सरलात् कठिनं प्रति। वैज्ञानिकानाम् एव तत् सिद्धान्तः भवति, क्षम्यतां, मनोवैज्ञानिकानाम् एव भवति। भाषामनोवैज्ञानिकानाम् एतत् मतं भवति, सर्वदा अस्माकं गमनं सरलात् कठिनं प्रति भवतु इति। परवर्ती प्रश्नमस्ति, पश्यन्तु। अध्यापनकथनं किम्? अध्यापनकौशलविषये असत्यकथनं किम् अस्ति? एतद् शिक्षणक्रियाभिः सम्बन्धितम् अस्ति। एतत् कक्षायाम् अन्तःक्रियापरिस्थितिः जनयति इति अभवत् तत्र। तृतीयविकल्पे वदति, एतत् छात्राणां शिक्षणे सहायतां करोति, एतत् शिक्षणे जन्मजातमेव भवति। पश्यामः चेत् तत्र सम्यक् विकल्पः किं भवति, असत्यं कथनं किम् इत्युक्ते एतत् शिक्षणक्रियाभिः सम्बन्धितं भवति, अर्थात् अध्यापनकौशलं शिक्षणक्रियाभिः सम्पर्कितं भवति, अत्र संशयः नास्ति। एतत् कक्षायाम् अन्तःक्रियापरिस्थितिः जनयति, कक्षामध्ये एव स्वयमेव अस्माकं मनसि हृदयात् एव एका अन्तःक्रिया एव सृष्टिः भवति, एतदपि सत्यमस्ति। छात्राणां शिक्षणे सहायतां करोति, एतदपि सत्यं भवति। अध्यापनकौशलं यानि अस्माकं 4 कौशलानि भवन्तु, अथवा पाठनसमये येषां विधीनां वयं प्रयोगं कुर्मः, एतत् सर्वं छात्राणां शिक्षणे अपि सहायतां करोति। किन्तु शिक्षणम् अथवा अध्यापनकौशलम् एकं जन्मजातम् अस्ति, तत् अशुद्धं भवति। यदि जन्मजातं भवति चेत् शिक्षकस्य पुत्रः सर्वदा शिक्षकः भवेत्, यथा तथा समाज इदानीं न दृश्यते। शिक्षकाणां पुत्राः भिन्नभिन्नक्षेत्रेषु गच्छन्ति, अतः जन्मजात इति नास्ति एव। शिक्षणं किं भवति, शिक्षणक्रियाभिः सम्बन्धितं भवति, कक्षायाम् अन्तःक्रियापरिस्थितिः जनयति, पुनश्च छात्राणां शिक्षणे सहायतामपि करोति, किन्तु एतत् जन्मजातं न भवति। परवर्ती प्रश्नः अस्ति, अन्वयव्यतिरेको विधौ अस्ति। अन्वयव्यतिरेक एतद् विधि अस्ति। प्रकृतिप्रत्ययो प्राधान्यं भवति, पुस्तकस्य प्राधान्यं भवति, सूत्रस्मरणस्य प्राधान्यं भवति, उदाहरणानां प्राधान्यं भवति। अन्वयव्यतिरेकविधि एतस्याः विधेः प्रयोगः कुत्र भवति, एतत् प्रारम्भिकसमये ज्ञातव्यम् अस्ति। एतस्याः प्रयोगः भवति पद्यशिक्षादानक्षेत्रे एव। तत्र मुख्यतः खण्डान्वय दण्डान्वयविधिद्वयं प्रचलति, किन्तु केषुचित् स्थानेषु अन्वयव्यतिरेकविधेः अपि प्रयोगः भवति। अतः अन्वयव्यतिरेकविधौ किं दर्शयति न, प्रकृतिप्रत्ययं प्रति अधिकं प्राधान्यं ददाति। तत्र सम्यक् विकल्पः किं भवति, प्रथमविकल्पः एव, प्रकृतिप्रत्ययोः एव प्राधान्यं भवति इति। परवर्ती प्रश्नं प्रति गच्छामः। प्रश्ने वदति, कस्य अपरनाम अस्ति क्रियाशीलसिद्धान्तः? कस्य विधेः अन्यनाम अस्ति क्रियाशीलसिद्धान्तः इति। प्रयत्नसिद्धान्तस्य, अनुकरणसिद्धान्तस्य, अभ्याससिद्धान्तस्य, मौखिककार्यसिद्धान्तस्य। अत्र सी स्थाने इ इति अभवत् एव, तत्र टैपिङ्ग् मिस्टेक् भवति। कस्य अपरनाम अस्ति क्रियाशीलसिद्धान्तः इति। प्रयत्नसिद्धान्तः, अनुकरणसिद्धान्तः, अभ्याससिद्धान्तः अथवा मौखिककार्यसिद्धान्तः। 4 विकल्पाः सन्ति, भवन्तः वक्तुम् अर्हन्ति एव। पश्यामः चेत् अत्र सम्यक् विकल्पः किं भवति, अत्र सम्यक् विकल्पः भवति अभ्याससिद्धान्तस्य इति। क्रियाशीलसिद्धान्तस्य अन्यनाम किम् अस्ति इत्युक्ते अभ्याससिद्धान्तः। अभ्यासमध्ये सः किं करोति, प्रयत्नं करोति।
अभ्यासमध्ये अनुकरणं करोति तत्र छात्रः कार्यं करोति। अभ्यास इति गृहकार्यमपि भवितुं तत्र अर्हति। क्रियाशील इत्युक्ते तत्र छात्रः संलग्नः भवति। क्रियाशीलस्य अन्य नाम किमस्ति? अभ्याससिद्धान्तः इति भवति। परवर्ती प्रश्नं पश्यामः। अन्वेषणप्रश्नेषु पुनः निर्देशनं कदा क्रियते? अन्वेषणप्रश्नेषु पुनः निर्देशनं कदा क्रियते? यदा छात्रः उत्तरं ददाति, यदा छात्रः उत्तरं न ददाति, यदा छात्रः आंशिकम् अपूर्णम् अशुद्धम् उत्तरं वा वदति, यदा छात्रः पूर्णं शुद्धम् उत्तरं ददाति। अन्वेषणप्रश्नेषु एतत् एकवारम् अवगच्छन्तु। अन्वेषणम् इत्युक्ते किं भवति? विषयस्य अन्वेषणं करणीयं। यत् वयं मातृभाषया खोजिवा इति वदामः ओडियाभाषया, ढूण्ढना इति हिन्दीभाषया भवति। अन्वेषणात्मकप्रश्नः कदा आवश्यकता भवति? यदा छात्रः उत्तरं ददाति चेत् अन्वेषणं तत्र आवश्यकता एव नास्ति शिक्षकस्य। यदा छात्रः उत्तरं न ददाति, एतस्मिन् क्षेत्रे शिक्षकः किं करोति? तस्य उत्तरं किमर्थं न उक्तवान् सः तद् ज्ञातुं प्रयत्नं करोति। छात्र आंशिकम् अथवा अपूर्णम् अशुद्धं वा उत्तरं ददाति। छात्र उत्तरम् अत्र वदति तृतीयविकल्पे, किन्तु तद् उत्तरं किं भवति? आंशिकं शुद्धं भवति चेत् तस्मिन् स्थाने किं करोति शिक्षकः एव तस्य किञ्चित् सहायतां करोति एव। यथा उदाहरणरूपेण अहं वदामि, भारतस्य राष्ट्रपतिः का अस्ति इति। इदानीं प्रश्नं करोति शिक्षकः, छात्रः वदति द्रौपदी इति भवति। सः मध्ये मध्ये किञ्चित् वक्तुं न शक्नोति। अनन्तरं सः वदति सा एका उत्कलीया अस्ति, सा एका किम् अस्ति, पुनश्च महिला अस्ति। एवं प्रकारेण अन्वेषणं तस्मिन् प्रश्ने एव सः उत्तरस्य अन्वेषणं करोति। एतदेव किं भवति? अन्वेषणात्मकप्रश्नः इति। छात्रः पूर्णशुद्धम् उत्तरं ददाति चेत् तत्र आवश्यकता एव नास्ति। अतः सम्यक् विकल्पः अत्र तृतीयविकल्पः भवति एव। परवर्ती प्रश्नः अस्ति, गृहकार्यस्य उद्देश्यम् अस्ति। गृहकार्यं वयं किमर्थं दद्मः? लेखनं प्रति अभिप्रेरणं, पठनं प्रति अभिप्रेरणं, स्वाध्याय प्रति अभिप्रेरणम्, अनुवाद प्रति अभिप्रेरणम्। अस्माकं लक्ष्यमस्ति छात्रः नाम स्वकीयकार्ये यत् पठितवान् तद् तस्य मनसि स्थिरः भवतु इति। तदर्थं किम् आवश्यकं? स्वाध्यायः आवश्यकम्। अतः गृहकार्यस्य अस्माकं मूलभूत उद्देश्यं किं भवति? मूलभूत उद्देश्यम् अस्माकं भवति एव स्वाध्यायं प्रति अभिप्रेरणं। छात्रः तु पठति, छात्रः तु लिखति, सर्वं कक्षासु करोति, किन्तु गृहं गत्वा तद् स्थिररूपेण कदा भविष्यति? यदि सः स्वाध्यायं करोति। अतः वयं किं कुर्मः? गृहकार्यं दद्मः। गृहकार्यस्य मुख्यम् उद्देश्यं किं भवति? स्वाध्यायं प्रति अभिप्रेरणम् इति। परवर्ती प्रश्नं प्रति गच्छामः। कस्मिन् कौशले अन्तिमप्रश्नः समस्यात्मकः भवति? प्रश्नं दृष्ट्वा भवन्तः एव अवगन्तुम् अर्हन्ति एव। समस्यात्मकप्रश्नः कुत्र आगच्छति? यस्य उत्तरं छात्र, समस्या इत्युक्ते कष्टं भवति, तस्य समाधानं भवितुं न अर्हति। अतः समस्यात्मकप्रश्नः कुत्र आगच्छति? प्रस्तावनाकौशले, व्याख्याकौशले, प्रदर्शनकौशले, प्रवाहकौशले। पश्यामः चेत् तत्र किं भवति? सम्यक् विकल्पः अत्र कस्मिन् कौशले इत्युक्ते प्रस्तावनाकौशले। सम्यक् विकल्पः अत्र भवति। कस्मिन् कौशले अन्तिमप्रश्नः समस्यात्मकः भवति इत्युक्ते यथा एकः प्रश्नः भवति, यदि शिक्षकः तत्र विषयं तस्य किं भवति, होली उत्सवे पाठयितुम् इच्छति, तदा सः शिक्षकः किं करोति? प्रस्तावनाप्रश्नः अस्ति, अस्माकं देशस्य नाम किम् अस्ति, तत्र वदन्ति भारतम् इति। भारते के उत्सवाः परिपालनं भवन्ति? तत्र छात्राः वदन्ति दसरा भवति, होली उत्सवः भवति, रथयात्रा भवति। एवं प्रकारेण विविधानाम् उत्सवानां विषये ते वदन्ति। अनन्तरं वदति सः शिक्षकः, वयं होली उत्सवं किमर्थं पालयामः? इदानीं छात्रः होली उत्सवं किमर्थं पालयामः इति न जानाति। अतः सः किं भवति? उत्तरं वक्तुं न शक्नोति। अतः तदेव किं भवति? समस्यात्मकप्रश्नः। अतः समस्यात्मकप्रश्नः कुत्र आगच्छति इत्युक्ते प्रस्तावनाकौशले एव। एतत् सर्वेषां स्पष्टं भवेत् एव। कस्मिन् कौशले अन्तिमप्रश्नः समस्यात्मकः भवति इत्युक्ते प्रस्तावनामध्ये एव। परवर्ती प्रश्नं प्रति गच्छामः। काव्यं, नाटकम्, इतिहासम् इत्यादीनां पठने के प्रश्नाः उपयोगिनो भवन्ति? काव्यं पठामः, वयं नाटकं पुनश्च पठामः, तदनन्तरं किं भवति? इतिहासं पठामः। इत्यादीनां पठने के प्रश्नाः उपयोगिनः भवन्ति? ततः के प्रश्नाः आगच्छन्ति? ये प्रश्नाः अस्माकं कृते उपयोगिनः भवन्ति। पुनरावृत्तिप्रश्नः, अवबोधप्रश्नः, विचारात्मकप्रश्नः, तुलनात्मकप्रश्नः। काव्यं, नाटकम्, इतिहासम् एते विषयाणाम् अस्माभिः पठनेन ततः वयं विचारविश्लेषणात्मकप्रश्नाः वयं प्राप्नुमः। अतः सम्यक् विकल्पत्र किं भवति? सी विकल्पः, विचारात्मकप्रश्नः इति। एते विषयाः पठनानाम् अस्माकं लक्ष्यं किं भवति? काव्यं, नाटकम्, इतिहासः इत्यादि विषये पठनद्वारा अस्माकं विचारात्मकप्रश्नान् वयं प्राप्नुमः। तदेव अस्माकं लाभः भवति एव।
परवर्ती प्रश्न प्रति गच्छामः। सर्वेषां शिक्षणकौशलानां केन्द्रबिन्दुः अस्ति श्यामपट्टकौशल, प्रवाहकौशल, प्रस्तावनाकौशल, प्रश्नोत्तरकौशल। सर्वेषां शिक्षणकौशलानां केन्द्रबिन्दुः अस्ति नाम यत्किमपि कौशलम् अस्ति तस्य सर्वेषां शिक्षणकौशलानां केन्द्रबिन्दुः किं भवति न प्रस्तावनाकौशल इति। अतः सम्यक् विकल्पत्र किं भवति प्रस्तावनाकौशलम् इति एव सम्यक् विकल्पत्र भवति। सर्वेषां शिक्षणकौशलानां केन्द्रबिन्दुः किं भवति प्रस्तावनाकौशलम्। परवर्ती प्रश्नं प्रति गच्छामः। प्रश्नोत्तरकौशले प्रश्नानां घटकः को नास्ति। प्रश्नोत्तरकौशले प्रश्नानां घटकः एतेषु कः नास्ति। संक्षिप्तता, अनुपयुक्तता, क्रमबद्धता, प्रासंगिकता। प्रश्नोत्तरकौशले प्रश्नानां घटकः एतेषु कः नास्ति इति प्रश्नं करोति एव। प्रश्नां यदा वयं कुर्मः अथवा उत्तरं एतेषु कः घटकं न भवति। प्रश्नोत्तरकौशलेषु एतत् कुत्र न भवति पश्यामः चेत् तत्र सम्यक् विकल्पः भवति अनुपयुक्तता इति। प्रश्नोत्तरकौशले प्रश्नानां संक्षिप्तता भवतु तदावश्यकं भवति, क्रमबद्धता तदपि आवश्यकता भवति, प्रासङ्गिकता अपि आवश्यकं भवति, किन्तु अनुपयुक्तता एव तत्र किम् एकः घटकः न भवति। अतः सम्यक् विकल्पः अत्र भवति अनुपयुक्तता इति। परवर्ती प्रश्नं प्रति गच्छामः। भाषणकौशलस्य सम्पादनाय साधनं विद्यते। भाषणकौशलसम्पादनार्थम् एतेषु किम् एकं साधनं भवति। कथाश्रवणं, पदक्रीडा, अभ्यासः, पठनं। भाषणकौशलसम्पादनाय साधनं विद्यते। पश्यन्तु कथाश्रवणं प्रथमे विकल्पे अस्ति कथाश्रवणं। कथाश्रवणद्वारा किं भवति छात्रस्य श्रवणकौशलस्य विकासः भवति न तु भाषणकौशलस्य। अतः प्रथमविकल्पः न सम्भवति एव। परवर्ती समये किमस्ति पदक्रीडा। पदक्रीडाद्वारा किं भवति छात्रस्य पदक्रीडा इति कुत्र व्यवह्रियते इत्युक्ते अत्र शब्दानां विकासार्थम् अर्थात् छात्रस्य शब्दज्ञानवर्धनार्थम् इत्युक्ते शब्दज्ञानस्य शब्दभण्डारस्य वृद्धिनिमित्तं पदक्रीडा इत्यादि भवति एव। अतः द्वितीयविकल्पः अपि न भवति। अन्ते अस्ति पठनं। पठनद्वारा तु पठनकौशलस्य विकासः भवति। अतः अन्त्यविकल्पः अपि न भवति। अतः सम्यक् किं भवति भाषणकौशलसम्पादनाय यदि साधनम् एतेषु किं भवति तद् किं भवति अभ्यासः इति। अभ्यासद्वारा वयं किं कर्तुं शक्नुमः भाषणकौशलस्य विकासं कर्तुं शक्नुमः। यथा अहं प्रारम्भिकसमये संस्कृतेन सम्यक् रूपेण वक्तुम् असमर्थः आसम्। परवर्ती समये किं कृतवान् अहं वारं अभ्यासं कृतवान्, संस्कृतेन सम्भाषणं कृतवान्, लिखितवान्, पठितवान्, चिन्तनं कृतवान्। येन कारणेन सम्भाषणस्य वर्धनम् अभवत् एव। साधनं किम् अस्ति तत् अभ्यासः एव। परवर्ती प्रश्नं पश्यामः। लिखित अभिव्यक्तिः कस्मिन् न भवति। लिखित अभिव्यक्ति कुत्र न आगच्छति। अत्यन्तं सरलः प्रश्नः अस्ति एव। विकल्पान् दृष्ट्वा भवन्तः वक्तुम् अर्हन्ति। लिखितरूपेण अभिव्यक्तिः इत्युक्ते स्वकीयं भावं प्रकटनार्थम् एतेषु कः न भवति कस्य आवश्यकता न भवति। पत्रलेखनं कुर्मः अत्र लेखनकार्यं चलति। निबन्धलेखने अपि लेखनकार्यं भवति। जीवनीलेखने अपि लेखनकार्यं भवति। किन्तु एतेषु वादविवादे किं भवति वादविवादक्षेत्रे अस्माकं सम्भाषणमेव चलति। अतः लिखित अभिव्यक्तिः कुत्र न आगच्छति इत्युक्ते वादविवादक्षेत्रे एव लिखित अभिव्यक्तेः आवश्यकता एव न भवति। अतः सम्यक् विकल्पत्र किं भवति ऑप्शन सी एव। परवर्ती प्रश्नः अस्ति पश्यन्तु। भाषापुस्तकस्य सर्वप्रथमः रचयिता कः। भाषापुस्तकस्य सर्वप्रथमरचयिता एतेषु कः भवति। जॉन डीबी, कॉमेन्सिस, किलफेट्रिक अथवा जिंगसिंग। पश्यामः चेत् एतेषु सम्यक् विकल्पः किं भवति प्रायः पाश्चात्यनामानि सन्ति अतः उच्चारणे अपि समस्या भवति। भाषापुस्तकस्य सर्वप्रथमरचयिता भवति कामेनियस् महोदयः भवति भाषापुस्तकस्य सर्वप्रथमरचनाकारः। परवर्ती प्रश्नं प्रति गच्छामः। शिक्षणं रुचिकरं कथं स्यात्। अस्माकं शिक्षणं कथं रुचिकरं भवेत् एव। विधिद्वारा भविष्यति। कौशलैः भिन्नभिन्नकौशलानां प्रयोगं कुर्मः चेत् तद् भवितुम् अर्हति। अर्थात् अस्माकं शिक्षणं छात्रोपयोगी अथवा छात्राणां रुचिकर कथं भविष्यति। यदि वयं छात्राणां कृते किं कुर्मः भिन्नभिन्नविधीनां प्रयोगं कुर्मः पाठ्यपुस्तकविधे प्रयोगं कुर्मः प्रत्यक्षविधे प्रयोगं कुर्मः तेन भवितुम् अर्हति वा। अथवा कौशलैः भिन्नभिन्नकौशलानां प्रयोगं कुर्मः तेन भवितुम् अर्हति वा। अथवा पुस्तकैः केवलं पुस्तकानाम् अभ्यासं कारयामः तेन भवितुम् अर्हति वा। अथवा अन्ते वदति दृश्यश्रव्यसाधनैः अथवा यद् उपकरणानि भवन्ति दृश्यश्रव्य उपकरणानां प्रयोगं कृत्वा। एकम् उदाहरणं वदामि। यदा अहं विद्यालये आसम् तत्र विद्यालयमध्ये परिवर्तनं भवति। यदा अष्टमी छात्राः आगच्छन्ति अष्टमी मध्ये ते संस्कृतं पठिष्यन्ति अथवा हिन्दी पठिष्यन्ति तत्र चयनं करणीयं भवति एव।
अतः बहवः छात्राः सप्तमीकक्षायां किं कृतवन्तः, उत्तमान् अङ्कान् हिन्दी मध्ये आनीतवन्तः। अतः बहवः छात्राः हिन्दीं प्रति गतवन्तः। एतादृशी सूचना यदा मया प्राप्ता तदा साक्षात् अहं किं दृश्यश्रव्य उपकरणैः, अर्थात् तत्र कक्षामध्ये स्मार्ट् बोर्ड् आसीत्, स्मार्ट् बोर्ड् इत्यस्य प्रयोगं कृत्वा दृश्यश्रव्य उपकरणानां प्रयोगं कृत्वा छात्रान् संस्कृतं प्रति आनीतवान् एव। अतः शिक्षणं कदा रुचिकरं भवति नाम दृश्यश्रव्यसाधनैः यदि वयं सम्यक् रूपेण दृश्यश्रव्यसाधनानाम् उपकरणानां प्रयोगं कुर्मः तर्हि अस्माकं शिक्षणं रुचिकरं भवत्येव। परवर्ती प्रश्नं प्रति गच्छामः। प्रश्ने वदति अन्ययन्त्राणाम् अपेक्षया कस्य यन्त्रस्य कार्यक्षमता अधिका भवति। यथा अन्ययन्त्राणि सन्ति, यथा दूरभाषम्, अत्र यन्त्राणां नाम अपि अस्ति एव, सङ्गणकयन्त्रं, दूरदर्शनस्य गणनयन्त्रस्य, टङ्कणयन्त्रस्य, टङ्कण इत्युक्ते टैप् मिशिन् भवति, गणनयन्त्र इत्युक्ते काल्कुलेटर् भवति, दूरदर्शनम् इत्युक्ते टीवी भवति, सङ्गणकम् इत्युक्ते कम्प्यूटर् भवति। एतेषां यन्त्राणाम् अपेक्षया कस्य यन्त्रः अधिकं कार्यं करोति। पश्यामः चेत् तत्र किं भवति, सम्यक् विकल्पः भवति सङ्गणकम् इति। दूरदर्शनस्य कार्यमपि सङ्गणकम् इदानीं करोति, गणना काल्कुलेटर् कार्यमपि सङ्गणकं करोति, टङ्कण टैपिङ्ग् कार्यमपि सङ्गणकं करोति। अतः सम्यक् विकल्पः किं भवति, कम्प्यूटर् इति। परवर्ती प्रश्नं प्रति गच्छामः। प्रतिकृति इति किं प्रकारकं साधनम् अस्ति। प्रतिकृति इति कीदृशम् एकं साधनम् अस्ति। दृश्यसाधनं, श्रव्यसाधनं, दृश्यश्रव्यसाधनं च न कोऽपि। पश्यामः चेत् तत्र सम्यक् विकल्पः किम् अस्ति, प्रतिकृति इति शब्दस्य अर्थम् एकवारं भवन्तः सम्यक् रूपेण अवगच्छन्तु। प्रतिकृति अर्थे जेरोक्स्, यथा एकं विवेकानन्दस्य एकं फोटोचित्रं कार्ड्बोर्ड् मध्ये यद् भवति किल, प्रतिकृति इत्युक्ते लिफ्लेट् इति वक्तुं न शक्नुमः, प्रतिकृति तदेव भवति। कार्ड्बोर्ड् मध्ये यत् चित्राणि भवन्ति, यथा विवेकानन्दस्य चित्रम् आवश्यकं तथैव पोस्टर्वत् एव भवति। प्रतिकृति इति कीदृशम् एकं साधनमस्ति इति दृश्यसाधनं भवति। अत्र सम्यक् विकल्पः भवति दृश्यसाधनम् इति। परवर्ती प्रश्नं गच्छामः। प्रश्ने वदति दण्डसूचकस्य प्रयोगः कदा भवति। दण्डं तु भवन्तः जानन्ति, सूचकः इत्युक्ते दण्डेन यदा वयं कञ्चित् सूचयामः तदेव किम् उच्यते, दण्डसूचकः इति। दण्डसूचकस्य प्रयोगः कदा भवति, शिक्षणात् पूर्वं, शिक्षणसमये, उभयोः समये, न कोऽपि। पश्यामः चेत् तत्र सम्यक् विकल्पः किं भवति, दण्डसूचकस्य प्रयोगः भवति अस्माकं शिक्षणसमये। एकं स्टिक् वत् एव भवति, इदानीं तु शिक्षकाः न स्वीकुर्वन्ति, एवं प्रकारेण एकं स्टिक् भवति, तदेव किं कुर्वन्ति एव पाठनसमये तस्य एव उपयोगः एव भवति। अतः दण्डसूचकस्य प्रयोगः कदा भवति इत्युक्ते दण्डसूचकस्य प्रयोगः भवति शिक्षणसमये एव। यदि शिक्षकः किं करोति, एकस्य दूरे अस्ति, श्यामपट्टात् दूरे अस्ति, दूरे यदा सः तिष्ठति तस्मिन् समये सः किमपि दर्शयितुम् इच्छति एव, कुत्र श्यामपट्टे किं लिखितम् अस्ति सः दर्शयितुम् इच्छति। अतः तस्मिन् स्थाने सः किं करोति, दण्डसूचकस्य व्यवहारं करोति। अथवा श्यामपट्टस्य एव उपरि अस्ति तस्मिन् स्थाने अपि सः किं करोति, दण्डसूचकस्य एव प्रयोगं करोति एव, यत् तत्र हस्तं न गमिष्यति, अतः दण्डसूचकस्य प्रयोगः भवति। अतः तत् किमुच्यते, शिक्षणसमये इति। परवर्ती प्रश्नः अस्ति, पश्यन्तु। श्यामफलकस्य आकृतिः अस्ति वृत्ताकार, आयताकार, वर्गाकार सर्वे। पश्यामः चेत् अस्माकं श्यामफलकस्य आकृतिः कीदृशी भवति। वृत्ताकार इत्युक्ते गोल्, आयताकार इत्युक्ते एवं प्रकारेण भवति, वर्गाकार इत्युक्ते एवं समानरूपेण भवति, अथवा सर्वे। भवन्तः अत्र सम्यक् विकल्पः किं भवितुम् अर्हति भवन्तः वक्तुं शक्नुवन्ति। एतावत्पर्यन्तं भवन्तः कुत्रापि वृत्ताकाररूपेण श्यामफलकं दृष्टवन्तः वा, न कदापि इति चिन्तयामि। वर्गाकृतिः अपि न कदापि दृष्टवन्तः। अतः सम्यक् विकल्पः किं भवति, अत्र कीदृशं श्यामफलकस्य आकृतिः कीदृशी भवति इत्युक्ते आयताकारः इति। अतः सम्यक् विकल्पः भवति आयताकारः। श्यामफलकस्य आकृतिः आयताकार एव भवति एव। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। विश्वविद्यालय शिक्षा आयोगस्य अपरं नाम अस्ति कोठारी आयोगः, मुदालियर् आयोगः, राधाकृष्णन् आयोगः, न कोऽपि। पश्यामः चेत् तत्र सम्यक् विकल्पः किं भवति, विश्वविद्यालय आयोगः भारतस्य प्रथम शिक्षणक्षेत्र आयोगः भवति एव, स्वाधीनभारतस्य। एतदपि किञ्चित् स्मरणे स्थापयन्तु। प्रथम आयोगः भवति एव विश्वविद्यालय आयोगः। तस्य अन्य नाम भवति राधाकृष्णन् आयोगः, यतोहि तस्य मुख्यः आसीत् स्वयमेव राधाकृष्णन् जी आसीत्, राधाकृष्णन् महोदय। अतः तस्य नाम्ना एव आयोगस्य नाम भवति। सर्वपल्ली राधाकृष्णन् महोदय तस्य आयोगस्य मुख्यः आसीत् एव।
अतः तस्य नाम्ना एव तत् किं भवति राधाकृष्णनायको इति भवति। परवर्ती समये पश्यन्तु कोठारी आयोगविषये मया पूर्वमपि उक्तमासीत् एव 1964-66 तमे एव एतस्य आयोगस्य एव निर्माणम् भवति एव शिक्षाक्षेत्रे। एतस्य मुख्यः आसीत् कोठारी आयोगस्य डॉक्टर दौलत स्वामी कोठारी महोदय। अतः तस्य नाम्ना एव तस्य आयोगस्य निर्माणं भवति। तद्वदेव मुदालियर आयोगः अस्ति। मुदालियर आयोगस्य अपि अन्य नाम किं भवति नाम माध्यमिकशिक्षा आयोगः इति। 1952-53 तमवर्षे एव एतस्य आयोगस्य एव आरम्भः भवति। एतस्यापि यः मुख्यः भवति सः भवति डॉक्टर लक्ष्मणस्वामी मुदालियर इति। तस्य नाम्ना मुदालियर आयोगस्य निर्माणं भवति। एतत् सर्वे समयानुगुणं स्मरणे स्थापयन्तु। 1948 मध्ये आगच्छति एव राधाकृष्णनायको अथवा विश्वविद्यालय आयोगः। मुदालियर आयोगः 1952-53, तद्वदेव 1964-66 तमवर्षे एव आगच्छति कोठारी आयोगः इति। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। शिक्षा संविधाने कस्यां सूच्यां निर्दिष्टा वर्तते? शिक्षा एतद् संविधानस्य कस्यां सूच्यां किं भवति निर्दिष्टरूपेण उल्लिखिता भवति एव। राज्यसूच्यां, केन्द्रसूच्यां, समवर्तिसूच्यां न कोऽपि। पश्यामः चेत् तत्र सम्यक् विकल्पः किं भवति? अत्र सम्यक् विकल्पः भवति के समवर्तिसूच्यां। शिक्षासंविधाने समवर्तिसूच्यामेव किं भवति उल्लिखिता एव अस्ति एव, अथवा निर्दिष्टरूपेण तत्र उल्लिखिता अस्ति। तत्र एवमपि अस्ति एतत् सर्वेषां कृते अस्ति शिक्षा। पुनश्च तत्र प्रारम्भिकशिक्षा, विद्यालयशिक्षा विषये अपि तत्र अधिकं ध्यानं दत्तवन्तः एव। विद्यालयशिक्षा इदानीं पर्यन्तं 15 वर्षपर्यन्तं सर्वेषां कृते प्राप्तव्यं। तदर्थम् अपि राज्यसर्वकारात् पुनश्च केन्द्रसर्वकारः व्यवस्थां करिष्यन्ति इति अपि नियमः भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। अत्र समवर्ति इत्युक्ते समानवर्ति इति अवगन्तव्यमेव। परवर्ती अस्ति पाठ्यशीर्षकस्य मुख्यसम्बन्धः भवति मुख्यपात्रस्य कथनेन सह, पाठस्य मुख्यांशेन सह, पाठस्य मुख्यसूक्तयः सह, सम्पूर्णपाठेन सह। यत् पाठस्य शीर्षकः भवति तद् शीर्षकः केन सह सम्बन्धितः भवति? यदि भवन्तः पश्यन्ति अत्र सम्यक् विकल्पः किं भवति? सम्पूर्णपाठेन सह भवति। यथा भवन्तः मेघदूतम् इति पश्यन्तु। सम्पूर्णं मेघदूतं पाठस्य शीर्षकम् अस्ति। तद् नायक इत्युक्ते मुख्यपात्रस्य कथनेन सह सम्बन्धितः भवति, पाठस्य मुख्य अंशेन सह सम्बन्धितः भवति, पाठस्य मुख्यसूक्तिसहितः अपि सम्बन्धितः भवति। अतः पाठस्य शीर्षकः सर्वदा केन सह सम्बन्धितः भवति इत्युक्ते सम्पूर्णपाठेन सह सम्बन्धितः भवति। अतः सम्यक् विकल्पः चतुर्थविकल्पः भवति एव। परवर्ती प्रश्नः अस्ति गद्यशिक्षणस्य अङ्गः वर्तते। एतेषु किं गद्यशिक्षणस्य अङ्गः भवति? वाचनं, वाक्य, विचारविश्लेषणम् अथवा सर्वे। भवन्तः अपि वक्तुम् अर्हन्ति एव एतेषु किं गद्यशिक्षणस्य अङ्गः भवति? वाचनं, व्याख्या, विचारविश्लेषणम् अथवा सर्वे। पश्यामः चेत् अत्र सम्यक् विकल्पः किं भवति? गद्यशिक्षणस्य अङ्गम् एकं वाचनं भवति। वाचनेषु आगच्छति वाचनस्य त्रिविधम् इत्युक्ते आदर्शवाचनम्, अनुवाचनं, पुनश्च मौनवाचनम्। अतः गद्यशिक्षणस्य वाचनम् एकः अंशः भवति। व्याख्या विषयस्य यदा व्याख्या भवति तदापि आवश्यकी भवति एव। अर्थात् मेघदूतम् इति विषयं भवन्तः स्वीकृतवन्तः, पाठं स्वीकृतवन्तः, क्षम्यतां, मेघदूतं तु पद्ये अस्ति एव। चिन्तयन्तु इदानीं गद्यमध्ये भवन्तः कादम्बरी स्वीकुर्वन्तु। कादम्बरीं भवन्तः किं कृतवन्तः? अथवा हर्षचरितं स्वीकुर्वन्तु। हर्षचरितं भवन्तः व्याख्यां कुर्वन्ति। इत्युक्ते विषयस्य संक्षिप्तं करणं कृत्वा तत्र शीर्षकं नीत्वा तत्र व्याख्यानं कुर्वन्ति। पुनश्च विचारविश्लेषणमपि कुर्वन्ति। नायकः यत् कृतवान् तत् सम्यक् कृतवान् अथवा न कृतवान्, एतादृश अपि चिन्तनानि तत्र आगच्छति। अतः सम्यक् विकल्पः अत्र किं भवति? गद्यशिक्षणस्य अस्माकं मूलभूतम् उद्देश्यं किं भवति? सर्वे इति। गद्यशिक्षणस्य एतेषु किम् अङ्गः भवति इत्युक्ते एते सर्वे। वाचनम् आवश्यकम् अस्ति, व्याख्या आवश्यकी भवति, विचारविश्लेषणमपि आवश्यकं भवति। अतः सम्यक् विकल्पः भवति एते सर्वे इति। परवर्ती प्रश्नः अस्ति गद्यस्य कति भेदाः सन्ति? यद्वयं गद्यमस्ति तद् गद्यं कति भेदः भवति? 2, 3, 4, 6। क्षम्यताम्, अत्र ए स्थाने सी इति अभवत् प्रारम्भिकसमये। ए इति एतत् भवेत् एव। गद्यस्य कति भेदाः सन्ति? पश्यामः चेत् गद्यस्य भेदद्वयं भवति। गद्यशिक्षणसम्पर्के अहं स्वतन्त्रं वीडियो अपि निर्मितवान्, तदपि भवन्तः गत्वा द्रष्टुम् अर्हन्ति। गद्यशिक्षणस्य भेदद्वयं भवति। एकं किम् अस्ति? आख्यायिका, द्वितीयमस्ति कथा। एकमस्ति आख्यायिका, द्वितीयं भवति कथा। इत्युक्ते सम्पूर्णं काव्यं यदि वयं पश्यामः, काव्यम् अस्माकं दृश्यं भवति, पुनश्च श्रव्यं भवति।
तत्रापि भागद्वयं भवति। दृश्येषु नाटकानि आगच्छन्ति, तत्रापि नाटकं, प्रकरणं, रूपकम् एवं भिन्नभिन्नरूपेण भवन्ति दृश्ये। तद् अनन्तरं किं भवति, श्रव्यम् अपि द्विविधं भवति। यथा श्रव्ये किं किं भवति, गद्यम् एकं भवति, पुनश्च त्रिविधं भवति, क्षम्यतां, श्रव्यं त्रिविधं भवति श्रव्यकाव्यम्। एकं गद्यं, द्वितीयं भवति पद्यं, तृतीयं भवति चम्पू। नैकाः अपि गद्यपद्ये अपि वदन्ति। अतः गद्यमपि द्विविधं तत्र भवति। एकं भवति कथा, अन्य एकः भवति आख्यायिका। कथामध्ये भवन्तः कादम्बरी एका कथं रूपेण स्वीकर्तुम् अर्हन्ति। अहम् उक्तवान् किल, गद्यस्य भेदद्वयम्। एकं किं भवति, कथा भवति, एतत् स्मरणे स्थापयन्तु। एकं किम् अस्ति, कथा भवति, अन्य एका का अस्ति, आख्यायिका। अपर एका का अस्ति, आख्यायिका इति। क्षम्यताम्, अत्र लेखने समस्या भवति, सम्यक् बोर्ड् नास्ति इति कारणात्। कथा अन्य एका किम् अस्ति, आख्यायिका अस्ति। अतः कथा अस्ति इति कारणात् कथायाः उदाहरणम् एकमेव भवन्तः प्राप्तुम् अर्हन्ति। अहम् उक्तवान् एव कादम्बरी इति। आख्यायिका हर्षचरितम् इति। उभयोः रचनाकारः बाणभट्टः अस्ति। कथामध्ये भवन्तः पञ्चतन्त्रं स्वीकर्तुम् अर्हन्ति, हितोपदेशः अपि स्वीकर्तुम् अर्हन्ति। एते सर्वे कथायाः अंशाः सन्ति एव। अस्तु, गद्ये कति भेदाः इत्युक्ते गद्यस्य भेदद्वयम्। एकम् अस्ति कथा, अन्य एका अस्ति आख्यायिका। एतस्मिन् सन्दर्भे एकं स्वतन्त्र वीडियों करोमि एव। तद् बहूनां संशयः भवति, तस्मात् कारणात्। परवर्ती प्रश्नः अस्ति, गद्यशिक्षणस्य अङ्गाः सन्ति। अङ्गः इति अभवत्। गद्यशिक्षणस्य अङ्गाः सन्ति 2, 3, 4, 6। पश्यामः चेत् गद्यशिक्षणस्य अङ्गत्रयं भवति। एकं भवति वाचनं, पुनश्च भवति व्याख्यानम्, अनन्तरं भवति विचारविश्लेषणात्मकप्रश्नः इति, अथवा विचारविश्लेषणम् इति भवति। पश्यन्तु, प्रारम्भिकसमये किं भवति, वाचनं चलति। एतदर्थं किं द्रष्टव्यम् इत्युक्ते, एतदर्थं भवन्तः पश्यन्तु पाठ्ययोजनां। गद्यशिक्षणस्य कति अङ्गाः सन्ति इत्युक्ते पाठ्ययोजनाम् एकवारम् अवलोकयन्तु। प्रारम्भिकसमये पाठ्ययोजनां किं भवति नाम, प्रस्तावना, उद्देश्ये कथनम्, एतत् सर्वं परं किम् आगच्छति, साक्षात् आगच्छति भवताम् आदर्शवाचनम्। अनन्तरं भवति अनुवाचनम्। अन्यम् एकं वाचनं भवति, तद् भवति मौनवाचनम्। अतः वाचनत्रयं वाचनमध्ये आगच्छति। द्वितीयं किमस्ति, व्याख्यानं। तत्र विषयस्य सारांशकथनं भवतु अथवा विषयस्य सरलीकरणं भवतु। एतत् सर्वं कुत्र आगच्छति, व्याख्याने एव। व्याख्यानमध्ये भवन्तः कष्टशब्दानामपि सरलीकरणम् अपि कुर्वन्ति। परवर्ती समये भवति विचारविश्लेषणं। विचारविश्लेषणात्मकप्रश्नाः भवन्ति। तत्र कीदृशं गद्यमस्ति, एतादृशाः अपि विषयाः तत्र आगच्छन्ति। अतः गद्यशिक्षणस्य अङ्गत्रयं भवन्ति एव। परवर्ती प्रश्नः अस्ति, उद्बोधनविधौ अन्तर्भुक्तो विधिः नास्ति। उद्बोधनविधि एतेषु कुत्र अन्तर्भुक्तं न भवति। व्युत्पत्तिविधि, दृश्यश्रव्यसाधनविधि, अभिनयविधि, कथाविधि। उद्बोधनविधेः प्रयोगः भवन्तः दृश्यश्रव्यसाधनेषु अपि भवति। तस्मिन् समये भवन्तः दृश्यश्रव्यसाधनानि दर्शयित्वा अपि व्याख्यानं कर्तुम् अर्हन्ति। अभिनयमध्ये अपि प्रयोगः भवति, कथाविधिमध्ये अपि प्रयोगः भवति। किन्तु व्युत्पत्तिविधि कुत्र आगच्छति इत्युक्ते व्याकरणशिक्षादानक्षेत्रे। अतः सम्यक् विकल्पः अत्र किं भवति, व्युत्पत्तिविधिः इति। परवर्ती प्रश्नं प्रति गच्छामः। प्रवचनविधौ अन्तर्भूतविधिः नास्ति। प्रवचनविधिमध्ये एतेषु कः अन्तर्भुक्तः न भवति इति प्रश्नं करोति एव। अनुवादविधि, प्रसङ्गविधि, पारिभाषविधि अथवा कोशविधि। प्रवचनविधिमध्ये अन्तर्भुक्तम् एतेषु किं न भवति इति प्रश्नं करोति एव। अनुवादविधि, प्रसङ्गविधि, पारिभाषविधि अथवा कोशविधि। पश्यामः चेत् अत्र सम्यक् विकल्पः भवति प्रसङ्गविधिः इति। प्रवचनविधिमध्ये अन्तर्भुक्तं न भवति, प्रसङ्गविधिः इति। परवर्ती प्रश्नं प्रति गच्छामः। पाठ्यपुस्तकविधेः प्रवर्तकः कः अस्ति। प्रोफेसर् वेस्ट महोदयः अथवा प्रोफेसर् फावेल् महोदयः, प्रोफेसर् वोकिल् महोदयः, प्रोफेसर् सुकारात् महोदयः। पश्यामः चेत् अत्र सम्यक् विकल्पः किं भवति, पाठ्यपुस्तकविधेः एव प्रवर्तकः भवति प्रोफेसर् वेस्ट महोदयः। प्रोफेसर् वोकिल् महोदय प्रत्यक्षपद्धते नाम प्रवर्तकः भवति। प्रश्नः कदाचित् भवितुमर्हति, वोकिल् महोदय कस्याः पद्धतेः प्रवर्तकः इति। तत्र भवन्तः वोकिल् महोदय इति वक्तुम् अर्हन्ति। पाठ्यपुस्तकविधेः प्रवर्तकः कः इत्युक्ते वेस्ट महोदयः भवति पाठ्यपुस्तकविधेः एव प्रवर्तकः। परवर्ती प्रश्नः अस्ति, प्राचीनशिक्षायाम् अनुशासनम् आसीत्। प्राचीनशिक्षायाम् अनुशासनं कुत्र आसीत्। प्रभावात्मकं, मुक्त्यात्मकम्, अवदानात्मकं, मिश्रव्यवहारात्मकं। सम्यक् विकल्पः अत्र किं भवति, भवन्तः वक्तुं शक्नुवन्ति एव। अत्र सम्यक् विकल्पः किं भवति, प्राचीनशिक्षायाम् अनुशासनम् आसीत् अवदानात्मक एव आसीत् अस्माकं प्राचीनशिक्षायाम् अनुशासनम् इति।
परवर्ती प्रश्नः अस्ति दलशिक्षणविधौ त्रीणि सोपानानि भवन्ति। दलगतसामूहिकशिक्षणं भवति, दलगतरूपेण यत् शिक्षणं चलति। व्यवस्था मूल्याङ्कनं योजना। अत्र प्रश्नं करोति दलशिक्षणविधौ त्रीणि सोपानानि सन्ति, एतेषां सुव्यवस्थितः क्रमः कः? दलगतशिक्षणस्य त्रीणि सोपानानि सन्ति वयं जानीमः, किन्तु तस्य सुक्रमः सम्यक् क्रमः एतेषु किम् अस्ति इति प्रश्नं करोति। पश्यामः चेत् व्यवस्था मूल्याङ्कनं योजना। पश्यन्तु, यदा कदापि एवं प्रकारेण प्रश्नः आगच्छति, क्रमविषये पृच्छति, सर्वदा किं भवति? मूल्याङ्कनम् अन्ते भवति। अतः मूल्याङ्कनं कुत्र अस्ति पश्यन्तु, ऑप्शन डी मध्ये मूल्याङ्कनम् अस्ति, ऑप्शन बी मध्ये मूल्याङ्कनम् अन्तिमे अस्ति। अतः प्रथमविकल्पः तृतीयविकल्पः अशुद्धं भवति। पश्यन्तु इदानीं द्वितीयचतुर्थविकल्पं व्यवस्था योजना मूल्याङ्कनम् अथवा योजना व्यवस्था मूल्याङ्कनं, सम्यक् विकल्पः अत्र किं? चतुर्थविकल्पः भवति। किमर्थम् इत्युक्ते पश्यन्तु, योजनां प्रारम्भिकसमये करणीया, अनन्तरं योजनानुगुणं व्यवस्था करणीया। व्यवस्थां कृत्य योजनां न भवति। यथा उदाहरणरूपेण एकं वदामि, भवन्तः गृहे उत्सवं पालयन्ति, 100 जनानां कृते भवन्तः भोजनस्य आयोजनं कुर्वन्ति, व्यवस्थां कुर्वन्ति। 100 जनाः आगत्य भोजनं करिष्यन्ति, तदर्थं भवन्तः व्यवस्थां कुर्वन्ति। व्यवस्थायाः पूर्वं किं भवति? योजना भवति। 100 जनाः आगच्छन्ति चेत् ते कुत्र भोजनं करिष्यन्ति, भोजने किं किं भविष्यति, एते सर्वे किं भवन्ति? योजना भवन्ति। अतः योजना प्रारम्भिकसमये, परवर्तिसमये व्यवस्था, अनन्तरं व्यवस्थायाः मूल्याङ्कनं। भवन्तः अवगतवन्तः इति चिन्तयामि। इदानीं दलगतशिक्षणविधौ सोपानानि भवन्ति, प्रारम्भिकसमये योजना, परवर्तिसमये व्यवस्था, अन्तिमे मूल्याङ्कनं। अत्र इति नास्ति, अन्यशिक्षणविधिमध्ये समानं चलति एव, योजना, व्यवस्था, अनन्तरं मूल्याङ्कनमेव। अन्तिमं प्रश्नं पश्यन्तु, क्षम्यतां, भारतीय शिक्षा आयोग अर्थात् हण्टर् शिक्षा आयोगस्य स्थापना कदा अभवत्? 1845, 1835, 1882, 1875। पश्यामः चेत् अत्र सम्यक् विकल्पः किं भवति? 1882 तमवर्षे एव किं भवति? भारतीय शिक्षा आयोगस्य एव आरम्भः भवति, स्थापना भवति। अतः सम्यक् विकल्पः अत्र भवति ऑप्शन सी एव। अस्तु मित्राणि, एतदेव अद्यतनसत्रमासीत्, यत्र वयं भिन्नभिन्नरूपेण बहूनां प्रश्नानाम् अपि आलोचनां कृतवन्तः। पुनश्च मिलामः आगामिसत्रे, तावत्पर्यन्तं विरमामि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरं। धन्यवादः मित्राणि, शुभरात्रि, नमस्कारः।